ఓం నమో నారాయణ. జై శ్రీకృష్ణ, జై గోవింద. శ్రీమన్నారాయణంలోని 74వ దశకం మధురాపురిలో శ్రీకృష్ణుని లీలా విలాసములు. సంప్రాప్తో మధురాం దినార్ధవిగమే తత్రాంతరస్మిన్ వసన్ ఆరామే విహితాశనః సఖిజనైర్యాతః పురీమీక్షితుం ప్రాపో రాజపథం चिरश्रुतिधृतव्यालोककौतूहलश्रीपुंसोद्यत गण्यपुण्यनिगणैः आकृष्यमाणोऽनु किं त्वत्पादद्युतिवत्सरागसुभगाः वन्मूर्तिवद्योषितः सम्प्राप्ता विलसत्पयोधररुचो लोलभवदृष्टिवत् हारिण्यस्त्वधुरस्थलीवदयिते मन्दस्मितप्रौढिवत् नैर्मल्योल्लसिताः चौघरुचिवद्राजत्कलापाश्रिताः तासामाकलयन्नपाङ्गवलनैः मोदं प्रहर्षाद्भुतव्यालोलेषु जनेषु तत्र रजकं कञ्चित् पठिं प्रार्थयन् कस्ते धास्यति राजकीयवसनं याहीति तेनोदितः सद्यस्तस्य करेण शीर्षमहृधाः सोपाप्य पुण्यां गतिं भूयो वायकमेकमायतमतिं तोषेण वेशोचितं दाश्वांसं स्वपदं निनेध सुकृतं को वेद जीवात्मनाम् मालाभिस्तबकैः स्तवैरपि पुनर्मालाकृता मानितो भक्तिं तेन वृतां दिदेशिथ परां लक्ष्मीं च लक्ष्मीपते कुब्जामब्जविलोचनां पथि पुनर्दृष्ट्वाङ्गरागे तया तत्ते साधु किलाङ्गरागमदधाः तस्या महान्तं हृदि चित्तस्थामृजुतामधा प्रथयितुं गात्रेऽपि तस्या स्फुटं गृह्णन्मञ्जुकरेण तामुदनयः तावज्जगत्सुन्दरीम् तावन्निश्चितवैभवास्तव विभो नान्त्यन्तपापा जनाः यत्किञ्चिद्ददते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकं गृह्णन्नः कुसुमादिकिञ्चन तदा मार्गे निबद्धाञ्जलिः आतिष्ठं भतः यतोऽद्य विपुलामार्तिं व्रजामि प्रभो येष्यामीति विमुक्तयापि भगवन् आलेपदात्र्या तया दूरात् कातरया निरीक्षितगतिः त्वं प्राविशो गोपुरम् आघोषानुमितद्वदागममहाहर्षोल्लसद्धेवकि वक्षोजप्रगलत्पयोरसमिषात् त्वत्कीर्तिरन्तर्गता आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येणानुतेजसानुपुरुषैः दूरेण दत्तान्तरः स्रग्भिर्भूषितमर्चितं वरधनुर्मामेति वादात् पुरः प्रागृह्णः समरोभयः किल समाक्राङ्क्षीरभाङ्क्षीरपि स्वः कंसक्षपणोत्सवस्य पुरतः
प्रारम्भतुर्योपमः चापध्वंसमहध्वनिस्तव विभो देवानरोमाञ्चयत् कंसस्यापि च वेपधुस्तदुदितः कोदण्डखण्डद्वयी चण्डाभ्याहतरक्षिपूरुषरवैः उत्कूलितो भूत्वया शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकां श्रीदाम्ना सह राधिका विरहजं खेदं वदन् प्रस्वपन् आनन्दन्नवतारकार्यघटनात् वातेश संरक्ष मां प्रान्तः सन्त्रस्तभोजक्षितिपतिवचसा प्रस्तुते मल्लतूर्ये सङ्घे राज्ञां च माञ्चानभिययुषि गते नन्दगोपेऽपि हर्म्यं कंसे सौधाधिरूढे त्वमपि सह बलः सानुगश्चारुवेषो रङ्गद्वारं गतो भूः कुपितकुवलया पीडनागावलीढम् हरे कृष्ण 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 हरे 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 राम రామ రామ హరే హరే. జై శ్రీకృష్ణ జయ గోవింద. శ్రీమన్నారాయణంలోని 74వ దశకం మధురాపురిలో శ్రీకృష్ణుని లీలా విలాసములు అనే దశకం సంపూర్ణం. జై శ్రీకృష్ణ జయ గోవింద. ఓం నమో నారాయణ. జై శ్రీరామ్.